यन्मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणं च पुना तु मां यन्मण्डलम् देवगणैः पूजितं। विप्रैस्तुतं। विप्रैस्तुतम् भावनमुक्तिकोविदम् तम् देवदेवम् प्रणमामि सूर्यम् पुनातु माम् तत्सविदुर्वरेण्यम् यन्मण्डलम् ज्ञानघनम् त्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातुमां तु मां तत्सविदुर्वरेण यन्मण्डलं गूढमतिप्रबोधम् धर्मस्य वृद्धिम् कुरुते जनाना यत्सर्वपापक्षयकारणं च पुना तु मां तत्सविदुर्वरेण यन्मण्डलं यदृग्यजुस्सामसु सम्प्रगीतम् प्रकासितं ये येन च भूर्भवस्वः पुनातु मा तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्छारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् सर्वजनेषु पूजितम् ज्योतिष्य कुर्यादिह यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलम् विश्वसृजां प्रसिद्ध उत्पत्तिरक्षा प्रलयप्रगल्भम् यस्मिन् जगत् संहरति अखिलञ्च पुनातु मां तत्सवितुर्वरेण सर्वगतस्य विष्णो आत्मा परन् धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योग पुनातु मां तत्सविदुर्वरेण यन्मण्डलम् देवविदो वदन्ति गायन्ति यच्छारणसिद्धसङ्घाः यन्मण्डलम् वेदविदस्मरन्ति पुनातु मां तत्सविदुर्वरेण न्मण्डलम् वेदविदोपगीतं यद्योगिनां योगपदानुगम्यम् तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां